सम्प्रति संस्कृत ई-पीजी पाठशालायां भवतां पुनः स्वागतम्। अहं मीरा द्विवेदी दिल्लीविश्वविद्यालयस्य संस्कृतविभागे कार्यरता अस्मि। अद्य वयं वेणीसंहारस्य एव कतिपयान् श्लोकान् पठिष्यामः। विगतपाठे अस्माभिः अधीतं युधिष्ठिरः चिन्तान्वितः दृश्यते। तस्य चिन्तायाः कारणं भीमस्य इयं प्रतिज्ञा वर्तते यत् अहम् अद्य एव दुर्योधनस्य वधं करिष्यामि, अन्यथा विफले सति चितारोहणं करिष्यामि। भीमस्य प्रतिज्ञां श्रुत्वा दुर्योधनः जलस्तम्भनीं विद्याम् आश्रित्य एकस्मिन् सरोवरे आत्मानं गोपायते। यदा इदं ज्ञातं भवति तदा भीमः तं बहिः आनेतुं कटुवचनैः तम् उद्वेजयति उत्तेजयति च। दुर्योधनः यदा बहिरायाति तदा भीमदुर्योधनयोर्मध्ये गदायुद्धं प्रचलति। गदायुद्धमध्ये एव श्रीकृष्णः पाञ्चालकमाध्यमेन युधिष्ठिराय सन्देशं प्रेषयति यत् विजयः सुनिश्चितः, अतः राज्याभिषेकस्य सज्जा करणीया। एतस्मिन् अन्तराले दुर्योधनस्य मित्रं चार्वाकः तत्र आगत्य मिथ्यासमाचारेण युधिष्ठिरं छलयति। सः कथयति यत् भीम-दुर्योधनयोर्मध्ये भीषणं गदायुद्धं सञ्जातं। तस्मिन् युद्धे बलरामस्य सङ्केतेन दुर्योधनेन भीमः व्यापादितः। सम्प्रति अर्जुनेन सह दुर्योधनस्य गदायुद्धं प्रचलति। गदायुद्धे अकुशलत्वात् अर्जुनस्य मृत्युः अवश्यं भाविनी वर्तते, अतः अहं मध्ये एव युद्धदर्शनं त्यक्त्वा अत्र आगतोऽस्मि। दुःखितः युधिष्ठिरः चितारोहणस्य निश्चयं करोति, यतोहि तस्यापि प्रतिज्ञा वर्तते यत् एकोऽपि ममानुजः मृत्युं यास्यति तथा अहं प्राणान् सन्धारयिष्यामि। अतः चितारोहणात् प्राक् सः बलरामं प्रति उपालम्बवचनं करोति यत् ज्ञातिः प्रीतिः मनसि न कृता, क्षत्रियाणां धर्मो अपि न विचारितः इत्यादिः। इतः परम् अद्य पठिष्यामः। सर्वप्रथमम् अयं श्लोकः द्रष्टव्यः। शाखारोधस्थगितवसुधा मण्डले मण्डिताशे पीनस्कन्धे सुसदृशमहामूलपर्यन्तबन्धे दग्धे दैवात् सुमहतितरौ तस्य सूक्ष्माङ्कुरेऽस्मिन् आशाबन्धं कमपि कुरुते छाययार्थी जनोऽयम्। भीमस्य मृत्युसमाचारेण दुःखितौ द्रौपदी युधिष्ठिरौ चितारोहणस्य निश्चयं कुरुतः। एतस्मिन् अवसरे द्रौपदी स्वसख्या बुद्धिमतिकया एकं सन्देशं सुभद्रायै प्रेषयति। सः कथयति यत् तव बद्ध्वाः उत्तरायाः प्रतिपन्नस्य गर्भस्य चतुर्थः मासः वर्तते, अतः सावधानेन अस्य रक्षा करणीया, यतोहि लोकान्तर्गतानाम् अस्माकं सर्वेषां कृते अयम् एव जलाञ्जलिदायकः भविष्यति। सः तस्य इदं वचनं श्रुत्वा युधिष्ठिरः कथयति यत् शाखारोधस्थगितवसुधा मण्डले मण्डिताशे। शाखानां रोधेन, शाखानां विस्तारेण, शाखारोधस्थगितवसुधा मण्डले, शाखानां विस्तारेण पिहितम् आच्छादितं वसुधामण्डलं भूवलयं येन तथा भूते तरौ दग्धे। तरौ इत्यस्य विशेषणपदं वर्तते, अर्थात् यस्य वृक्षस्य शाखाः बहुदूरं यावत् विस्तीर्णाः सन्ति तथा भूते वृक्षे।
मंडिताशे मंडिताः आशाः येन तथा भूते तरौ दग्धे सुशोभित दिग्विभागे पीनस्कंधे स्थूलतम शाखा भागे तरौ दग्धे इति सुसदृश महामूल पर्यंत बंधे सुसदृश समान विशाल मूल भागत्वात् यावत् आलबाले तरौ वृक्षे दैवात् दैव दुर्विपाकात् दैववशात् दैव दुर्विपाकात् दग्धे भस्मीभूते दावाग्नौ इत्यादौ दावाग्नि माध्यमेन भस्मीभूते विनष्टे सति कोपि छायायार्थी अयं जनः एषा द्रौपदी तस्य अस्मिन् सूक्ष्मतमे अंकुरे लघुतमे प्ररोहे आशाबन्धं कुरुते आशासूत्रं वंश प्रतिष्ठापनाय अभिलाषासूत्रं बध्नाति। तात्पर्यम् इदमस्ति यत् यदा ज्ञातं भवति भीमस्य युद्धे मृत्युः सञ्जाता तदा युधिष्ठिरः मरणस्य निश्चयं करोति, तेन सह द्रौपदी अपि मरणाय निश्चयं करोति। अतः मरणात् प्राक् सुभद्रायाः गर्भस्य उपरि आशाबन्धनं करोति, आशां बध्नाति यत् भविष्ये अयमेव जलाञ्जलिदायकः भविष्यति। सा एकेन रूपकेण निजमनोभावं प्रकटयति यथा कोऽपि विशालः वृक्षः यस्य शाखा प्रशाखाः दूरदूरान्तरं यावत् विस्तीर्णाः एवं मण्डिताशाः शाखा प्रशाखाभिः समन्वितः वृक्षः सुदृढस्तम्भयुक्तः वृक्षः दैवात् दैववशात् यदि विनष्टः सञ्जायते तदा सूर्यातपपीडितः कोऽपि जनः छायायाः अभिलाषी सन् तस्य सूक्ष्मे प्ररोहे आशाबन्धनं कुर्यात् यत् भविष्ये अयम् एव छायादानं करिष्यति इति रूपेण तद्वत् इयं द्रौपदी अपि सुभद्रायाः तस्य गर्भस्थस्य शिशोः उपरि आशां बध्नाति यः सम्प्रति स्वमातुः गर्भतः बहिरपि न आयातः इति विडम्बना। शाखारोधस्थगितवसुधामण्डले शाखानां रोधेन स्थगितं वसुधामण्डलं येन तादृशे एतेन पदेन पाण्डवानां वंशविस्तारो ध्वन्यते यत् विस्तीर्णः पाण्डुवंशः अद्य विनाशापन्नः दृश्यते। मण्डिताः आशाः येन तादृशे येन पाण्डवानां यशः प्रसारो ध्वन्यते। पीनस्कन्धे पीनः स्कन्धः यस्य तादृशे तथा च सुसदृश महामूलपर्यन्तबन्धे सुसदृशानि विशालानि मूलानि तेषां पर्यन्तेषु बन्धः तादृशे एतेन पाण्डवानां वंशस्य स्थायित्वं ध्वन्यते। अत्र द्रौपदीगतस्य युधिष्ठिरगतस्य च शोकस्य परिपाकात् करुणरसः आस्वाद्यते। अप्रस्तुतस्य वृक्षदाहस्य वाच्यत्वेन वर्णनं कृत्वा प्रस्तुतस्य वंशनाशस्य गम्यत्वेन प्रतीतिकारणात् अप्रस्तुतप्रशंसालङ्कारः। छन्दः मन्दाक्रान्तः अस्ति। मन्दाक्रान्ताम्बुधिरसनगैर्मभोनतौ ताद्गुरु चेत् इति रूपेण लक्षणम्। अपरं पद्यं द्रष्टव्यं। नाहं रक्षो न भूतो रिपुरुधिर्जलालादिताङ्गप्रकामं निस्तीर्णोरुप्रतिज्ञा जलनिधिक्रोधनः क्षत्रियोऽस्मि। भो भो राजन्यवीरा समरशिखिशिखा दग्धशेषा कृतं वः त्रासेनान्येन लीनैः हतगजतुरगान्तर्हितैरास्यते यत्। समन्तपञ्चकक्षेत्रे दुर्योधनं व्यापाद्य तस्य रक्तेन सिक्तशरीरः भीमः यदा स्वशिबिरम् आयाति तदा रक्तेन
दुर्लक्ष्यत्वात् तं दृष्ट्वा सैनिकाः इतस्ततः पलायन्ते। तान् सर्वान् विगतभयान् कर्तुकामः भीमः वक्ति इदं पद्यं यत् नाहं रक्षो न भूतो नाहं रक्षः नाहं भूतः, अहं न तो राक्षसः न भूतः पिशाचः अस्मि। प्रत्युत प्रकामं रिपुरुधिरजलाल्लादिताङ्गप्रकामं, प्रकामं यथेच्छं, रिपुरुधिरजलैः शत्रुशोणितसलिलैः स्नातत्वात् आह्लादिताङ्गः प्रहृष्टावयवः अहम् अस्मि, अहं भीमः अस्मि। अग्रे कथयति निस्तीर्णोरुप्रतिज्ञा जलनिधिगहनः। निस्तीर्णः उरुप्रतिज्ञा शक्तिभञ्जनविषयकं शपथरूपं दुस्तरसागरसमुत्तीर्णः अहं भीमः अस्मि। कोपनः क्षत्रियोऽस्मि, कोपनः कुपितः, क्षत्रियः राजन्यः अस्मि। अर्थात अहं सः भीमः येन उरुविषयिनी शक्तिभञ्जनविषयिनी अथवा उर्वी प्रतिज्ञा समुत्तीर्णा एवं भूतः अहं भीमः अस्मि, कुपितः क्षत्रियः अस्मि। एवं सः आश्वस्तं करोति सैनिकान्, भो भो राजन्यवीरा समरशिखशिखा दग्धशेषाः, समरशिखशिखा दग्धशेषाः। भो भो राजन्यवीराः, रे रे भो भो रे रे राजन्यवीराः क्षत्रियशूराः कीदृशाः? समरशिखशिखा दग्धशेषाः। समरशिखशिखा समरं युद्धं, समरशिखि युद्धाग्निज्वालाभिः दग्धावशिष्टाः, दहनाद् अवशिष्टाः। कृतं वह त्रासेन, वह युष्माकं यः भयः अलम्, अलम् त्रासेन अलम् भयेन। अतः यस्मात् भयात् भयवशात् हतकरितुर्गान्तर्हितैः हतानां करीणां तुर्गाणाम् अश्वानाम् अन्तर्हितैः मध्ये प्रच्छन्नैः मृतानां करीणां गजानां तुरंगाणां मध्ये प्रच्छन्नैः आस्यते उपविश्यते। समन्तपञ्चकचारिणः भीतान् सैनिकान् सम्बोध्य भीमो ब्रवीति इदं पद्यं यद् मामालोक्य भवन्तः किमर्थम् इतस्ततः पलायन्ते? अहं न तु राक्षसः न वा भूतः। प्रत्युत शत्रोः रक्तजलैः स्नातशरीरः पूर्णप्रतिज्ञः कुपितः क्षत्रियोऽस्मि। रे रे योद्धानलज्वालायां दहनाद् अवशिष्टाः किमर्थं भवद्भिः मृतगजानां घोटकानां च पृष्ठे आत्मानः प्रच्छाद्यन्ते सम्प्रति निर्भयाः भवन्तु। भीमः कथयति निस्तीर्णोरुप्रतिज्ञा जलनिधिगहनः। अत्र उरुप्रतिज्ञा इत्यस्य तात्पर्यद्वयं वर्तते। उर्वी प्रतिज्ञा, विशाला प्रतिज्ञा अथवा उरुविषयिनी शक्तिभञ्जनविषयिनी प्रतिज्ञा वा। सा एव जलनिधिगहनं तत् निस्तीर्णं येन स तथा भूतः अहं भीमः। रिपुरुधिरजलाल्लादिताङ्गः, रिपोः रुधिरम् एव जलं तेन आह्लादितानि अङ्गानि यस्य तादृशः। इदं पदम् अपि भीमस्य विशेषणं। समरशिखशिखा दग्धशेषाः। समर एव शिखि, शिखि इति अग्निः, समर एव शिखि तस्य शिखाभिः दग्धाः तेभ्यः शेषाः इति। हतकरितुर्गान्तर्हितैः हताः मृताः, करिणः तुर्गाश्च तैः अन्तर्हितैः प्रच्छन्नैः इति। रसः भयानकः, ओजोगुणश्च। प्रतिज्ञाजलनिधि समरशिखशिखा। अत्र प्रतिज्ञायाः उपरि जलनिधेः आरोपः, समरस्य उपरि च शिखशिखायाः आरोपः। अत्र रूपकालङ्कारः। छन्दः स्रग्धरा। अत्र
समस्त रिपुवद्भूतस्य कार्यस्य संग्रहात् अवमर्शसन्धेः आदाननामकं सन्ध्यङ्गं यथा दशरूपके उक्तम् आदानं कार्यसंग्रह इति। अन्यत् पद्यं भूमौ क्षिप्तं शरीरं निहितमिदम् अस्त्रिक्चन्दनाभं निजाङ्गे लक्ष्मीरार्ये निषण्णा चतुरुदधिपयः सीमया सार्धमूर्व्या भृत्या मित्राणि योधाः कुरुकुलमखिलं दग्धमेतद्रणाग्नौ नामैकं यद्ब्रवीषि क्षितप तत् नामैकं यद्ब्रवीषि क्षितिप तदधुना धातृराष्ट्रस्य शेषम्। दुर्योधनस्य रक्तेन सिक्तशरीरं दुर्लक्ष्यं भीमम् अभिज्ञातुम् असमर्थो युधिष्ठिरः तं दुर्योधनशङ्कया हन्तुम् उपक्रमते। तदा भीमः निजपरिचयं दत्त्वा दुर्योधनस्य वधविषये सूचयति। सः कथयति शरीरं भूमौ क्षिप्तं निजाङ्गे इदं चन्दनाभम् अस्त्रिक् निहितं चतुरुदधिपयः सीमया ऊर्व्या सार्धं लक्ष्मीः निषण्णा आर्ये। लक्ष्मीः निषण्णा पाठभेदे निषक्ता। आर्ये भृत्या मित्राणि योधाः एतत् अखिलं कुरुकुलं रणाग्नौ दग्धं क्षितिप अधुना यत् धातृराष्ट्रस्य नाम ब्रवीषि तत् एकं शेषम्। शरीरं भूमौ क्षिप्तं शरीरं कलेवरं भूमौ पृथिव्यां क्षिप्तं प्रक्षिप्तं कलेवरं पृथिव्यां प्रक्षिप्तं निजाङ्गे स्वावयवे इदम् एतत् चन्दनाभं चन्दनतुल्यम् अस्त्रिक् रुधिरं निहितम् अनुलिप्तम्। इदं चन्दनाभम् अस्त्रिक् निहितम् अर्थात् स्वावयवे एतत् चन्दनतुल्यं रुधिरम् अनुलिप्तम्। चतुरुदधिपयः सीमया ऊर्व्या सार्धं लक्ष्मीः निषण्णा। चतुः उदधिपयः सीमया चतुः सागरजलसीमायुक्तया ऊर्व्या भूम्या सार्धं समं सह लक्ष्मीः राज्यश्री। आर्ये देवे देवे अर्थात् युधिष्ठिरे त्वयि निषण्णा स्थिता। भृत्याः सेवकाः मित्राणि सुहृदः योधाः भटाः एतत् इदम् अखिलं सर्वं कुरुकुलं कुरुवंशः रणाग्नौ युद्धानले दग्धं कुरुकुलं भस्मीभूतं। क्षितिप राजन् युधिष्ठिराय सम्बोधनमस्ति। क्षितिप राजन् अधुना सम्प्रति धातृराष्ट्रस्य धृतराष्ट्रपुत्रस्य दुर्योधनस्य तत् पूर्वे ख्यातम् एकं नाम अभिधानमात्रं शेषम् अवशिष्टम् यद् ब्रवीषि यत् उच्चारयसि नाम्ना विना तस्य न किमपि अवशिष्टम् एतस्मिन् रणे इति भीमस्य भावः। भीमः युधिष्ठिरं कथयति यत् मया दुर्योधनस्य वधं कृत्वा तस्य रक्तं स्वाङ्गेषु अवलिप्तं तस्य मृत्युना सार्धं भवान् चतुःसमुद्रसीमान्तपृथिव्याः राजलक्ष्म्याः च स्वामी सञ्जातः। तस्य सर्वे भृत्याः मित्राणि योद्धारः मृत्युम् उपागताः। कुरुकुलस्य समूलं विनाशो अभवत्। अतः हे राजन् सम्प्रति दुर्योधनः नाममात्रेण अवशिष्टः। एतस्मिन् पद्ये वीररसः ओजोगुणश्चास्ति। रणाग्नौ अत्र रणस्योपरि अग्नेः आरोपात् रूपकालङ्कारः। छन्दः सृग्धरा। नाटकस्य एतस्मिन् भागे भीमेन स्वसम्पादितस्य स्वानुभूतस्य कार्यस्य प्रतिपादनात् निर्वहणसन्धेः निर्णयनामकं सन्ध्यङ्गं साहित्यदर्पणे उक्तम् अनुभूतार्थकथनं निर्णयः इति। पृष्टा येनासि राज्ञां सदसि नृपशुना तेन दुःशासनेन स्त्यानान्येतानि तस्य स्पृशमम करयोः पीतशेषाण्यसृञ्जि कान्ते राज्ञः कुरूणां मतिसरसमिदं मद्गदाचूर्णितोरोरङ्गे अङ्गे शृङ्निशक्तं तव रिपुजनितस्यानलस्योपशान्त्यै। विजयानन्तरं दुर्योधनरक्तेन अलक्ष्यशरीरं भीमं दृष्ट्वा सम्भ्रान्तां द्रौपदीं सान्त्वयितुं स्वयमेव भीमः
दुर्योधनस्य शोणितेन सिक्तेन पाणिना द्रौपद्याः केशान् संयमितुम् उपक्रमते। सः कथयति, कान्ते, राज्ञां सदसि येन नृपशुना तेन दुःशासनेन कृष्टासि तस्य मम करयोः पीतशेषाणि एतानि स्त्यानानि असृञ्जिस्पृश। तव रिपुजनितस्य अनलस्य उपशान्त्यै मद्गदाचूर्णितोरोः कुरूणां राज्ञः अतिसरसम् इदम् अस्रिक् अंगे अंगे निषक्तम्। कान्ते प्रिये, द्रौपद्याः कृते सम्बोधनं। कान्ते प्रिये, राज्ञां सदसि, राज्ञां मनुजेश्वराणां सदसि सभायां, दुर्योधन सभायां, येन नृपशुना, येन मनुजपशुना, तेन दुःशासनेन दुर्योधनानुजेन कृष्टा, बलाद् आनीतासि त्वं। तस्य दुःशासनस्य मम मे करयोः हस्तयोः पीतशेषाणि पानानन्तरम् अवशिष्टानि एतानि करस्थानि स्त्यानानि निबिडानि असृञ्जि रक्तानि स्पृश आमृश। दुर्योधनः दुःशासनस्य रक्तस्य स्पर्शनाय निवेदयति द्रौपद्यै। तव ते रिपुजनितस्य शत्रूत्पादितस्य अनलस्य अग्नेः, अनलस्य अपमानभूतस्य अग्नेः उपशान्त्यै उपशमनार्थं मद्गदाचूर्णितोरोः मम गदया भङ्गसक्थनोः कुरूणां कौरवाणां राज्ञः नृपस्य अर्थात् दुर्योधनस्य अतिसरसम् अतिद्रवीभूतम् इदम् एतत् असृक् रक्तम् अंगे अंगे प्रत्यङ्गं प्रत्यवयवं निषक्तं संसक्तं। भीमः द्रौपदीं कथयति, राजसभामध्ये येन मनुजपशुना दुःशासनेन केशकर्षणेन तव परिभवः कृतः तस्य पानानन्तरम् अवशिष्टं निबिडं रक्तं ममाञ्जलिपुटे सञ्चितम् अस्ति। अस्य स्पर्शेन आत्मानं तोषय। अयं परिभवो यस्यादेशेन अभूत्, यः कुरूणां राजा आसीत् तस्य उरुयुगलं चूरयित्वा तस्य रक्तं मया आत्मनः अंगे अंगे निषक्तम्। मां दुर्योधनं मत्वा अलं त्रासेन इदं रक्तं तव परिभवजनितस्य वह्नेः उपशमनाय भवेत्। एतस्मिन् श्लोके वीररसः, अत्र असृङ् इत्यस्य उपरि चन्दनस्य आरोपः व्यङ्ग्यः वर्तते, अतः गुणीभूतव्यङ्ग्यः। अत्र राज्ञः कुरूणाम् अत्र विपरीतलक्षणया राजभावस्याभावः, तेन कौरवसाम्राज्यविनाशो ध्वन्यते। पूर्वे यः कुरूणां न तु अस्माकं सर्वेषां राजा आसीत्, यः दुर्योधनः, अद्य तस्य समूलं विनाशः अभवत्। छन्दः तु सृग्धरा एव। एतस्मिन् श्लोके कुरूणाम् अतिसरसमिदम् इत्यस्य स्थाने सरसस्थाने रुधिर, अंगे अंगे शृङ्निषक्तम् इत्यस्य स्थाने अंगे अंगेषु सक्तं, रिपुजनितस्य अनल इत्यस्य स्थाने परिभवजस्य अनलः इति पाठाः अपि प्राप्यन्ते। भीमस्य केशसंयमनकार्यस्य अन्वेषणात् निर्वहणसन्धेः विबोधनामकं सन्ध्यङ्गम्। अग्रे अयं श्लोकः पठितव्यः। क्रोधान्धैर्यस्य मोक्षात् क्षतनरपतिभिः पाण्डुपुत्रैः कृतानि प्रत्याशं मुक्तकेशान्यनुदिनमधुना पार्थिवान्तः पुराणि। कृष्णायाः केशपाशः कुपितयमसखो धूमकेतुः कुरूणां दिष्ट्या बद्धः प्रजानां विरमतु निधनं स्वस्ति राज्ञां कुलेभ्यः। द्रौपद्याः केशपाशबन्धनानन्तरं नेपथ्येन घोषणया राजन्यकुलम् अभयं क्रियते। क्रोधान्धैर्यस्य मोक्षात् इति, अर्थात् यस्य मोक्षात् क्रोधान्धैः क्षतनरपतिभिः पाण्डुपुत्रैः अनुदिनं प्रत्याशं पार्थिवान्तः पुराणे मुक्तकेशानि कृतानि। अधुना कुरूणां कुपितयमसखः धूमकेतुः कृष्णायाः केशपाशः दिष्ट्या बद्धः। प्रजानां निधनं विरमतु,
राज्ञां कुलेभ्यः स्वस्ति। यस्य मोक्षात्, यस्य केशकलापस्य मोक्षात् उन्मोचनात्, क्रोधान्धैः क्षतनरपतिभिः पाण्डुपुत्रैः क्रोधान्धैः कोपकलुषितैः क्षतनरपतिभिः हतनृपैः पाण्डवपुत्रैः पाण्डवैः अनुदिनं प्रतिदिनं प्रत्याशं प्रतिदिशं पार्थिवान्तः पुराणे राज्ञाम् अवरोधपुराणे मुक्तकेशानि निर्बन्धकचानि कृतानि विहितानि। मुक्तकेशानि निर्बन्धकचानि। अधुना इदानीं कुरूणां कौरवाणां कुपितयमसखः क्रुद्धयमराजमित्रं धूमकेतुः उत्पातगृहः कृष्णायाः द्रौपद्याः केशपाशः कचकलापः दिष्ट्या सौभाग्यात् बद्धः संहृतः। अतः प्रजानां जनतायाः निधनं मरणं विरमतु विरामं यातु। राज्ञां नृपाणां कुलेभ्यः वंशेभ्यः स्वस्ति समस्तु। द्रौपद्याः केशमोचनकारणात् महासमरो अभवत्। अनेनैव कारणेन कुपितैः पाण्डुपुत्रैः अखिलाः दिशः राजन्यविहीनाः कृताः। परिणामतः दिशि दिशि तेषाम् अन्तःपुरस्य स्त्रियः वैदव्यात् मुक्तमूर्धजाः सञ्जाताः। एकस्याः अपमानात् अयं विनाशः अभूत्। अतः भीमः कथयति यत् कुपितयमराजसदृशः कुरुकुलस्य कृते च धूमकेतुसदृशः अयं द्रौपद्याः केशपाशः सम्प्रति संयतः। अतः प्रजानां नाशो न करणीयः। समरानलदग्धशेषाणां क्षत्रियाणां कल्याणम् अस्तु। अत्र एतस्मिन् श्लोके उत्साहस्य प्रकाशनात् वीररसः ओजः गुणः। द्रौपद्याः केशपाशस्य बन्धनेन व्यङ्ग्यभूतस्य कौरवपराजयस्य प्रकारान्तरेण कथनात् अत्र पर्यायोक्त अलङ्कारः। केशपाशस्य कुपितयमेन सादृश्यात् उपमालङ्कारः। केशपाशस्योपरि धूमकेतोः आरोपात् रूपकालङ्कारः। प्रजानां विरमतु निधनम् इत्यस्य कृते केशपाशस्य बन्धनं कारणत्वेन वर्णनात् अत्र काव्यलिङ्गालङ्कारः अपि वर्तते। छन्दः तु सृग्धरा। नभस्थलसञ्चारिणा सिद्धजनेन अभिनन्दितत्वात् अभूतार्थप्राप्तिः वर्तते। एतस्मिन् नाटकस्य एतस्मिन् भागे नभस्थलसञ्चारिणा सिद्धजनेन अभिनन्दितत्वात् अभूतार्थप्राप्तिः। अतः निर्वहणसन्धेः उपगूहननामकम् अङ्गं वर्तते। अन्यत् पद्यं द्रष्टव्यं। कृतगुरुमहदादिक्षोभसम्भूतमूर्तिं गुणिनमुदयनाशस्थानहेतुं प्रजानाम् अजममरमचिन्त्यं चिन्तयित्वापि न त्वां भवति जगति दुःखी किं पुनर्देव दृष्ट्वा। विजयानन्तरं यदा श्रीकृष्णः युधिष्ठिरम् अभिनन्दति तदा असौ तं प्रति आत्मनः कृतज्ञतां विज्ञापयति। यत् साक्षात् ईश्वरः यस्य मङ्गलान्याशास्ते तस्य विजयः सुनिश्चितः एव। अतः कथयति देव अन्वयः देव कृतगुरुमहदादिक्षोभसम्भूतमूर्तिं गुणिनं प्रजानाम् उदयनाशस्थानहेतुम् अजम् अमरम् अचिन्त्यं त्वां चिन्तयित्वा अपि जगति दुःखी न भवति पुनः दृष्ट्वा किम्। अनुवादः देव भगवन् कृतगुरुमहदादिक्षोभसम्भूतमूर्तिं कृताः निर्मिताः गुरुवः महान्तः महदादिक्षोभाः प्रकृतिमहदहङ्कारादितत्त्वानां सञ्चलनैः सम्भूताः समुत्पन्नाः। सम्भूता समुत्पन्ना मूर्तिः तनु यस्य तं गुणिनं सत्त्वादिगुणावच्छिन्नं प्रजानां लोकानाम् उदयनाशस्थानहेतुम् उत्पत्तिलयस्थितिकारणम् अजम् अजन्मानम् अमरम् अविनाशिनम् अचिन्त्यम् अवाङ्मनसगोचरं त्वां भवन्तं चिन्तयित्वा ध्यात्वा जगति संसारे लोके दुःखी आकुलः न भवति न जायते पुनः दृष्ट्वा निरीक्ष्य किं कथं भवितुं शक्यते कोऽपि दुःखी इति। युधिष्ठिरः कथयति हे देव
लोके तव ध्यानमात्रेणैव प्राणी दुःखी न भवति तर्हि दर्शनं कृत्वा कथं भवितुं शक्यते। वयं भाग्यशालिनः भवतः दर्शनेन कृतार्थाः स्मः। अपि च भवान् सततं हितं चिन्तयन् अस्माकं कल्याणं कामयते, अतः धन्याः वयं। कीदृशः देवः? तस्य विशेषणत्वेन उच्यते अस्य परमेश्वरः अवाङ्मनोगोचरः प्रजानाम् उत्पत्तिस्थितिनाशहेतुः अस्ति। प्रकृतेः महदादितत्त्वानां संक्षोभेन दृश्यमानमूर्तित्वात् असौ निर्गुणोऽपि सगुणः प्रतिभाति। अत्र शान्तरसः वर्तते। यद् अचिन्त्यं तत् चिन्तयित्वा जनः कथं दुःखविमुक्तो भवेत् इति विरोधः, यद् अजम् अमरं च तत् महदादिक्षोभसम्भूतमूर्तिः कथं स्यात् इत्यत्रापि विरोधः। परम अध्यात्मदिशा विरोधः भक्तिदिशा विचारेण विरोधपरिहारात् अत्र विरोधाभासालङ्कारः। छन्दः मालिनी ननमययुतेयं मालिनी भोगी लोकै। नाटकस्य इत्यस्मिन् स्थले यस्य स्वयमेव भगवान् मङ्गलानि आशास्ते तस्य कुतः विजयात् अन्यत् इति युधिष्ठिरः दुःखोपगमं दर्शयति। दशरूपके उक्तं समयो दुःखनिर्गमः इति। क्रोधान्धं सकलं हतं रिपुकुलं पञ्चाक्षतास्ते वयं पाञ्चाल्या मम दुर्नयोपजनितस्तीर्णो निकारार्णवः त्वं देवः पुरुषोत्तमः सुकृतिनं मामादृतो भाषसे किं नामान्यदतः परं भगवतो याचे प्रसन्नादहम्। यदा युद्धे विजयलाभानन्तरं राज्याभिषेके सति श्रीकृष्णः युधिष्ठिरं पृच्छति यत् कथय महाराज किम् अस्मात् परं संहितं सम्पादयामि। एतद् वचनं श्रुत्वा आत्मनः सन्तोषं प्रकटयति युधिष्ठिरः। अन्वयः क्रोधान्धं सकलं रिपुकुलं हतं ते वयं पञ्च अक्षताः पाञ्चाल्या मम दुर्नयोपजनितः निकारार्णवः तीर्णः त्वं देवः पुरुषोत्तमः आदृतः सुकृतिनं मां भाषसे अतः परम् अन्यत् किं नाम अहं प्रसन्नात् भगवतः याचे। युधिष्ठिरः कथयति यत् क्रोधान्धं कोपकलुषितं सकलम् अखिलं रिपुकुलं शत्रुकुलं हतं नष्टं ते विजयिनः वयं पाण्डवाः वयं पञ्च पाण्डवाः अक्षताः कुशलाः पाञ्चाल्या द्रौपद्या मम मे दुर्नयोपजनितः दुर्नीत्योत्पादितः निकारार्णवः अपमानसागरः तीर्णः उदतारि त्वं भवान् देवः ईश्वरः पुरुषोत्तमः पुरुषश्रेष्ठः आदृतः सम्मानितः सुकृतिनं पुण्यवन्तं मां युधिष्ठिरं भाससे संवदसि अतः अस्मात् परम् एतस्मात् अधिकम् अन्यत् अपरं किं नाम कीदृशं वस्तु अहं युधिष्ठिरः प्रसन्नात् तुष्टात् भगवतः ईश्वरात् याचे प्रार्थये। युधिष्ठिरः कथयति यत् प्रसन्न ईश्वरः किं किं न ददाति। अहं तु प्रसन्नेन भवता यत् किञ्चित् प्राप्तं तेनैव तुष्टोऽस्मि। भवता इच्छातोऽप्यधिकं प्रदत्तम् अस्मभ्यम् अतः परं याचितुं न समर्थोऽस्मि। किं किं प्रदत्तं देवेन उच्यते कौरवविहितापकाराद् आविर्भूतक्रोधात् अस्माभिः पाण्डवैः अखिलं शत्रुकुलं भवत्कृपया ध्वस्तं। वयं पञ्चपाण्डवाः भीषणयुद्धेऽपि कुशलाः स्मः। द्यूतक्रीडाजन्यायाः मम दुर्नीतेः कारणात् जनितः द्रौपद्या दुस्तरोपमानसागरोऽपि समुत्तीर्णः। भवान् परमेश्वरः साक्षात् सौभाग्यशालिनं माम् आदरेण भाषसे अन्यत् किम् अवशिष्टं यद् अहं भवन्तं याचे। सफलतालाभात् कृष्णविषयिनी युधिष्ठिरस्य रतिप्रकाशनात् अत्र भावध्वनिः विद्यते। निकारार्णवः अर्णव इव निकारः अत्र लुप्तोपमा अथवा निकार एव अर्णवः इति रूपकम्। अर्णवस्य उपमानात् अपमानस्य अनुभूतेः आधिक्यम् असहनीयता निस्तारस्य काठिन्यं च ध्वन्यते। शार्दूलविक्रीडितं छन्दः। नाटकस्य एतस्मिन् भागे काव्यसंहाराख्यः निर्वहणसन्धिभेदः वर्तते।
श्रीकृष्णस्य वरदानदानेच्छानन्तरं युधिष्ठिरस्य वचनमिदं। साहित्यदर्पणे उक्तं वरदानसम्प्राप्तिः काव्यसंहारः इष्यते इति। अन्तिमं पद्यं द्रष्टव्यम्। अकृपणमरुक्श्रान्तं जीव्याज्जनः पुरुषायुषं भवतु भगवन् भक्तिर्द्वैतं विना पुरुषोत्तमे दैतभुवनो विद्वद्बन्धुर्गुणेषु विशेषवित् सततसुकृती भूयात् भूपः प्रसादितमण्डलः। भरतवाक्यस्य एतस्मिन् पद्ये युधिष्ठिरः सर्वेषां कृते मङ्गलकामनां करोति। अतः कथयति सः, अकृपणमरुक्श्रान्तं जीव्याज्जनः पुरुषायुषं। जनः अकृपणम् अरुक्श्रान्तं पुरुषायुषं जीव्यात्। जनः लोकः अकृपणम् अदीनः सन् अरुक्श्रान्तं रोगेण अपरिश्रान्तं भूत्वा पुरुषायुषं जीव्यात्। पुरुषायुषं मानवायुपर्यन्तं जीवेत्। भवतु भगवन् भक्तिर्द्वैतं विना पुरुषोत्तमे। भगवन् प्रभो देव पुरुषोत्तमे देवे भगवति द्वैतं विना अद्वैतात्मिका भक्तिः भूयात्। दैतभुवनः दैतं भुवनं यस्य दैतभुवनः लोकानुरागी विद्वद्बन्धुः विदुषां बन्धुः पंडितानां बान्धवः गुणेषु विशेषवित् गुणानां विशेषानुरागी सततसुकृती भूयात्। निरन्तरम् अनवरतं सुकृति पुण्यकर्मा पुण्यानुरागी भूपः राजा प्रशासकः भूयात् भवेत्। तथा च प्रसादितमण्डलः भूपः अन्यच्च कथं भूयात्? प्रसादितमण्डलः प्रसादितं मण्डलं येन तथा भूतः अनुरक्तशासनः भूयात् भवेत्। शतायुर्वै पुरुषः इति श्रुतिवचनानुसारं मानवः पुरुषस्य निर्धारितायुः पर्यन्तं जीवेत्। जगति कोऽपि रोगपीडितः न स्यात्। परमात्मनि भेदबुद्धिं विना भक्तिः भूयात्। शासकः लोकस्नेही पंडितानां बन्धुः गुणज्ञः राजसंघानां नियन्ता च भवेत्। लोकस्नेही राजा प्रजाकल्याणाय प्रभवति। अतः उक्तं दयितभुवनः। यतोहि यः दयितभुवनः भवति लोकस्नेही भवति एवं भूतः राजा प्रजाकल्याणाय चरति विचरति। विद्वद्बन्धोः राज्ञः शासने ज्ञानविज्ञानशिल्पकलादीनां समुन्नतिर्भवति। प्रसादितमण्डलस्य राज्ञः शासनं स्थिरं भवति। भगवद्भक्तः आत्मनः प्रतिकूलानि परेषां न समाचरेत् इति भावेन समेषां हिताय आचरति। एतस्मिन् श्लोके हरिणीछन्दः न समरसलागः षड्वेदैर्हयैर्हरिणीमता। नाटकस्य एतस्मिन् भागे सुशासनाय कल्याणकामनया प्रशस्तिनामकः निर्वहणसन्धेः भेदः साहित्यदर्पणे अस्य लक्षणमुक्तं नृपदेशादिशान्तिस्तु प्रशस्तिः इति अभिधीयते। इत्थम् अस्माभिः वेणीसंहारस्य केचन श्लोकाः पठिताः। वेणीसंहारनाटकम् अतीव रम्यं हृद्यं मनोहारी च वर्तते। एतैः पद्यैः स्थालीपुलाकन्यायेन प्रमाणीकृतम्। वेणीसंहारस्य प्रारम्भे अङ्के शान्तिस्थापनायाः शान्तिप्रस्तावस्य च वैफल्येन नाटकस्य समारम्भः अभवत् तथा च अस्य समाप्तिः शान्तिस्थापनायाः कामनया अभवत्। अतः भारतीयपरम्परानुसारम् एकः सन्देशः अपि प्रदत्तः यत् प्रजानां लोकानां प्रशासकानां सर्वेषां क्षमस्तु इति। अहम् अत्रैव विरामं भजामि। धन्यवादाः।